శ్రీ గురుభ్యో నమః. హరి ఓం. గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్నోతిభిः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रयवतु. गणेशाय नमः. सरस्वत्यै नमः. श्रीगुरुभ्यो नमः. हरि ओम्. भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः यशेम देवहितं यदायुः. स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु. ओम शांति शांति शांतिः. नमस्ते गणपतये. त्वमेव प्रत्यक्षं तत्त्वमसि. त्वमेव केवलं कर्तासि. त्वमेव केवलं धर्तासि. त्वमेव केवलं हर्तासि. त्वमेव सर्वं खल्विदं ब्रह्मासि. त्वं साक्षात् आत्मासि नित्यं. ऋतं वच्मि सत्यं वच्मि. अवत्वं माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः. त्वं सच्चिदानन्दाद्वितीयोऽसि. त्वं प्रत्यक्षं ब्रह्मासि. त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं तत्तो जायते. सर्वं जगदिदं तत्तस्तिष्ठते. सर्वं जगदिदं त्वयि लयमेष्यते. सर्वं जगदिदं त्वयि प्रध्येते. त्वं भूमिरापो नलो निलो नभः. त्वं चत्वारि वाक्पदानि. त्वं गुणत्रयातीतः. त्वम् अवस्थात्रयातीतः. त्वं देहत्रयातीतः. त्वं कालत्रयातीतः. त्वं मूलाधारस्थितोऽसि नित्यम्. त्वं शक्तित्रयात्मकः. त्वां योगिनो ध्यायन्ति नित्यम्. त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुवरोम्. गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः. अर्धेन्दुरसितम् तारेण रद्धम्. एतत्त्वमनुस्वरूपम्. गकारः पूर्वरूपम्. अकारो मध्यमरूपम्. अनुस्वारश्चान्तरूपम्. बिन्दुरुत्तररूपम्. नादः सन्धानम्. गगुंहिता सन्धिः. ऐषा गणेशविद्या गणकऋषिः. निःश्रुद्गायत्रे छन्दः गणपतिर्देवता. ओम गं गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं दशष्ट्यादो प्रकृतेः पुरुषाः परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो नाथपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः।
निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः स्वर्णाय नमः स्वर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत्सोमस्य सूर्यस्य सर्वलिङ्गद्वस्तापयति पाणिमन्त्रम् पवित्रम् सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व माम् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कालविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमतनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो गुरुदस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दी प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तत्पुरुषाय विद्महे स्वर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णतग्रष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात् भास्कराय विद्महे महद्वितकराय धीमहि तन्नो आदित्य प्रचोदयात् ऐश्वानराय विद्महे राधीलाय धीमहि तन्नो अग्नि प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात् साई रामाय विद्महे आत्मारामाय धीमहि तन्नो बाबा प्रचोदयात् आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वम् नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमान्नित्यम् विश्वम् नारायणम् हरिम् विश्वमेवेदम् पुरुषस्तद्विष्णुवदेवते अधम् विश्वस्यात्मेश्वरकम् शाश्वतकम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायण परो ज्योतिरात्मा नारायणः परः नारायण परम् ब्रह्मतत्त्वम् नारायणः परः नारायण परो ध्यानम् नारायणः परः यश्च किञ्चित् जगत् सर्वम् दृश्यते श्रूयते वा
अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगुम् समुद्रेऽन्तम् विश्वशम्भुवम् पद्मघोषप्रतीकाशिकम् हृदयम् चाप्यधोमुखम् अधो निश्चाविदस्यान्तेनाभ्यामुपरितिष्ठते बालमालाकुलम् भाति विश्वस्यायतनम् महत् सन्ततकुम् शिलाभिस्तुलम् भत्याघोषसन्निभम् तस्यान्ते सुशिरकम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोऽघ्रभुग्विपचन् तिष्ठन्नाहारमुजरः कविः तिर्यगोर्धमदर्श्याहीरश्मयस्तस्य सन्तता सन्तापयतु स्वम् देहमापादतलमस्तकः तस्य मध्ये वह्निशिखाणीयोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे पवाश्वरः एवारशोकवत्तन्वे वेदावास्वत्यणोपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्र श्रोक्चरः परमेश्वराट् हृदगम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् जातवेदसे सुनवामसो ममराति यतो निदहादिवेदः सरः परिषदति दुर्गानि विश्वानावेव सिन्धुन्दुरिता यज्ञे तामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु दुष्टाम् दुर्गाम् देवीगुम् शरणमहम् प्रपद्ये सुतरसे नमः अग्ने त्वम् पारयानुभ्यो अस्मान् स्वस्तिभिरतु दुर्गानि विश्वा ओश्च पृथिवी बहुलानोर्वी भवातो गायतुलयाय शियो वैश्वाणिनो दुर्गः जातवेदसिन्धुन्ननावादुरितादिवर्षिः अग्ने अत्रिवन्मनसा गृणाणोऽस्माकम् बाध्यविदातनूनाम् हृतराजितकम् सहमानमुग्रमग्निगुम् हुवेम परमार्थतस्तात् सरः परिषदति दुर्गानि विश्वासा मध्ये भोऽतिदुरिताध्यग्निः रत्नोऽशिकमेभ्योऽत्वरेषु धनाच्चहोदानभ्यच्छदस्य वाञ्छाग्नेर्धनमुम् विप्रयस्वास्मभ्यम् च सौमघमायजस्व गोभिर्जुष्टमहिजो निषिग्धम् तवेन्द्रविष्णोरुणसञ्चरेम आगस्य वृष्टमपि संवसानो वैष्णवीम् लोकहेमादयन्त कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दिव्यप्रचोदयात् मेधा देवी दुषमाणा विश्वासी भद्रा सुमनस्य माना त्वया दुष्टानुदमाना दुरुक्तान् बृहत्पदेव विदधे सवीराः त्वया दुष्टऋषर्भवति देवि त्वया ब्रह्मागतश्रीरुतत्वया त्वया दुष्टस्य त्रम् विन्दते वसुसानो दुषद्भद्रविणो न मेधे मेधाम् महीन्द्रो ददातु मेधाम् देवी सरस्वती मेधाम् मे अश्विना भुवावा दत्ताम् पुष्करस्रजा अप्सरासु जया मेधा गन्धर्वेषु जयन्मनः दैवी मेधा सरस्वती सामाम् मेधा सुरभिर्गुस्वाहा आमाम् मेधा सुरभिर्विश्वरूपा हिरण्यवर्णाम् जगतीजगम्याम् ओर्जस्वते पयसा विन्वमाना सामाम् मेधा सुप्रतीकाजुषन्ताम् मयि मेधाम् मयि प्रजाम् मयि अग्निस्थेजो ददातु मयि मेधाम् मयि प्रजाम् मयेन्द्रहेन्द्रियम् ददातु मयि मेधाम् मयि प्रजाम् मयि सूर्यो भ्राजो ददातु हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानसु हरेण नागम् निहितम् गुहायाम् विप्राजते तद्गतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्था सन्न्यासयोगा गतयः शुद्धसत्त्वा हे ब्रह्मलोके धुमरान्तकाले परामृता परिमुच्छन्ति सर्वे
दक्षरं विभावं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसग्रस्तम् तत्रापि दघ्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य परस्य महेश्वरः। ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यमोदो दैशवे नमः नमस्ते सुधन्वने बाहुभ्यामुदते नमः या तेषु शिवसमाजिमं बभूवते नमो शिवासनव्यायातपतया नो रुद्रनिलय या ते रुद्रशिवाधनूरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिजागसी यामिषुं गिरिशन्तहस्ते बिभर्षस्तभे शिवां गिरध्रतां कुरु वाहिगुंसे पुरुषं जगत् शिवेन वचसा त्वा गिरिशाख्या वदामसि तथा नः सर्वमिज्जगत् यक्ष्मकं सुमना असत् अद्य वोचदधिभक्ता प्रथमो देव्यो अयीगुच्च सर्वान् जम्पयन् सर्वाच्चयातु धान्यः असौ व्यस्ताम्रो अरुणोत बभ्रुः मङ्गलः ये क्षेमागुं रुद्राभितो दिक्षु स्मृता सहस्रसो वैशागुं वेणयीमहे असौ व्योपदर्भदिनीलग्रीवो विलोहितः उदैनं गोपादृशन्नदृशन्नुदहार्यः उदैनं विश्वाभूतानि चतुष्टौ मृडयादिनः नमोऽस्त्वनीलग्रीवाय सहस्राच्छाय मेढुषे अनो ये अस्य सत्त्वानोऽहं देभ्यो करन्नमः रमुञ्जतन्वनस्तमुपयोराग्नियोर्जाम् यास्य देहस्तैषवः पराधा भगवोपम अवदत्यतु नुस्त्वगुं सहस्राच्च शतेषुते निशीरिशल्याणां मुखाशुभो न सुमना भव विज्जिन्दनुर्गवर्धिनो विशल्यो बाणवागुं मुत अनेशन्नस्येषवापुरस्य निषङ्गतिः या देहेर्मेदुष्टमहस्ते बभूवधे तनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उपाभ्यामुदधे नमो बाहुभ्यां तव धन्वने हरिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो यस्तभारे अस्मन्निदेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वधाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च गोल्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय तरणाय च नमः आधार्याय च लाभ्याय च नमः षष्ट्याय च पैन्याय च नमः हत्याय च प्रभाख्याय च त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् शञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगच्च मे निर्विणञ्च मे यन्ता च मे धर्ता च मे श्रयमश्च मे धृतिश्च मे विष्णुञ्च मे महच्च मे संविच्च मे अज्ञात्रञ्च मे सोश्च मे मृदुश्च मे शैरञ्च मे लयश्च मरुतञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवादुश्च मे दीर्घायुध्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे शूषा च मे सुधिनञ्च मे ॐ यो
योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रभावापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वाग्नेरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नवामायतनम् आयतनवान् भवति यो वश्यतपदायतनं वेद आयतनवान् भवति आपो वा अमुष्यतपदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्रमदायतनं वेद आयतनवान् भवति आपो वै चन्द्रमदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत् संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सराभं प्रतिष्ठितां वेद प्रत्येव तिष्ठते राजाधिराजाय प्रसय्यसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः। शान्ति शान्ति शान्तिः। यदक्षरपदभ्रष्टं मात्राहीनं यद्भवेत् तत्सर्वं संयतां देवनारायणि नमोऽस्तुते। गर्गबिन्दुमात्राणि पदपादाक्षराणि च योराणि चादिरिक्तानि समस्तता ईश्वरः अपराधसहस्राणि क्रियन्ते हर्निशं मयः शरणं नास्ति त्वमेव शरणं मम कारुण्यभावेन रक्ष रक्षसा ईश्वरः। हरिः ओं तत्तत्रे साईश्वरार्पणमस्तु। श्रीगुरुभ्यो नमः। हरिः ओं।
गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश गजमुख गणपति देवा
भवानी शंकर रत्न विभूषित भवानी शंकर रत्न विभूषित भवानी शंकर रत्न विभूषित भवानी
रमण गिरिधारी गोविंद सदा शिव चंद्रशेखर शंकर सदा शिव चंद्रशेखर
शान्तिः समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की जय।